श्रीमद् वाल्मीकिरामायणम् अयोध्याकाण्डम् एकषष्टितमः सर्गः। पतिव्रता वरिष्ठापि कौसल्या पुत्रशोका सहिष्णुतया तद्दुरवस्थां सम्भावयन्ती दशरथमुपालभते। वनं गते धर्मरते रामे रमयतां वरे कौसल्या रुदति वार्ता भर्तारमिदमब्रवीत्। यद्यपि त्रिषु लोकेषु प्रतितं ते महद्यशः सानुक्रोशो वदान्यश्च प्रियवादी च राघवः। कथं नरवरश्रेष्ठ पुत्रौ तौ सह सीतया दुःखितौ सुखसंवृद्धौ कथं दुःखं सहिष्यतः। सा नूनं तरुणी श्यामा सुकुमारी सुकोचिता कथमुष्णं च शीतं च मैथिली विसहिष्यते। भुक्तवाशनं विशालाक्षी सुपदं शान्विनं शान्त्वितं शुभं वन्यं नैवारमाहारं कथं सीतोपभोक्ष्यते। गीतवादित्रि वादित्र निर्घोषं श्रुत्वा शुभसमन्विता कथं क्रव्यादसिंहानां शब्दं श्रोष्यत्यशोभनं। महेन्द्रध्वजसङ्काश क्वनुच्छेते महाभुजः भुजं परिगसङ्काशम् उपाधाय महाबलः। पद्मवर्णं सुकेशान्तं पद्मनिश्वासमुत्तमं कदा द्रक्ष्यामि रामस्य वदनं पुष्करेक्षणं। वज्रसारमयं नूनं हृदयं मेन संशयः अपश्यन्त्यानतं यद्धे फलतीदं सहस्रधा। यत्त्वया करुणं कर्म व्यपोह्य मम बान्धवाः निरस्ता परिधावन्ति सुखार्हा कृपणावने। यदि पञ्चदशे वर्षे राघवः पुनरेष्यति जह्यात् राज्यं च कोशं च भरतो नोपलक्ष्यते। भोजयन्ति किल श्राद्धे केचिद्वानेव बान्धवान् ततः पश्चात् समीक्षन्ते कृतकार्याद्विजोत्तमान्। तत्र ये गुणवन्तश्च विद्वांसंश्च द्विजातयः न पश्चात्ते अभिमन्यन्ते सुधामपि सुरोपमाः। ब्रह्मणेष्वपि वृत्तेषु भक्तशेषं द्विजोत्तमाः। नाभ्युपेतुपमलं प्राज्ञा शृङ्गच्छेदमिवर्षभाः। एवं कनीयसा भ्रात्रा भुक्तं राज्यं विशाम्पते। भ्राता ज्येष्ठो वरिष्ठश्च किमर्थं नावमन्यते। न परे नाहृतं भक्ष्यं व्याघ्रः खादितुमिच्छति। एवमेव नरव्याघ्रः परलीढं न मन्यते। हविराज्यं पुरोढाश कुशायूताश्च खादिराः नैतानि यातयामानि कुर्वन्ति पुनरध्वरे। तथा ह्यातमिदं राज्यं हृतसारं सुरामिव नाभिमन्तुमलं रामो सोमाभिवाध्वरम्। नैवं विध समत्कारम् नैदविधम् असमत्कारं राघवो मर्शयिष्यति। बलवानिव शार्दूलो बालधेरभिमर्शनं नैतस्य सहिता लोके भयं कुर्युमहामृगे। अधर्मं त्विह धर्मात्मा लोकं धर्मेण योजयेत्। नन्वसौ काञ्चनैर्बाणैर्महावीर्यो महाभुजः युगान्तैव भूतानि सागरानपि निर्दहेत्। सतादृश सिंहबलो वृषभाक्षो नरर्षभः
स्वयमेव हतः पित्रा जलजेनात्मजो यथा विजाति चरितो धर्मशास्त्रे दृष्टः सनातनैः यदि ते धर्मनिरते त्वया पुत्रे विवासिते गतिरेका पतिर्नार्या द्वितीया गतिरात्मजः तृतीया ज्ञातयो राजन् चतुर्थी नैव विद्यते तत्र त्वं मम नैवासि रामश्च वनमाहितः न वनं गन्तुमिच्छामि सर्वतः हता त्वया हतं त्वया राष्ट्रमिदं स राज्यं हतास्म सर्वा सह मन्त्रिभिश्च हता समुत्रास्मि हताश्च पौरा सुतश्च भार्या च तव प्रहृष्टौ इमां गिरं दारुण शब्दे संहितां निशम्य रामेति मुमोह दुःखितः ततः स शोकं प्रविवेश पार्थिवः स्वदुष्कृतं चापि पुनस्तता स्मरत् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे एकषष्टितमः सर्गः।